वेंकटेशो वासुदेव प्रद्युम्नोमिति विक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेंकटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपति कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः श्रीधरः पुंडरीकाक्षः सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धेकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानंत गोविंदो विष्णुर्वेंकटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेंकटेशो वासुदेव प्रद्युम्नोमिति विक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेंकटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपति कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः श्रीधरः पुंडरीकाक्षः सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धेकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानंत गोविंदो विष्णुर्वेंकटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेंकटेशो वासुदेव प्रद्युम्नोमिति विक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेंकटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपति कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः श्रीधरः पुंडरीकाक्षः सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धेकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानंत गोविंदो विष्णुर्वेंकटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेंकटेशो वासुदेव प्रद्युम्नोमिति विक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेंकटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपति कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः श्रीधरः पुंडरीकाक्षः सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धेकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानंत गोविंदो विष्णुर्वेंकटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेंकटेशो वासुदेव प्रद्युम्नोमिति विक्रमः
संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धेकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेव प्रद्युम्नोमिति विक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धेकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेव प्रद्युम्नोमिति विक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धेकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेव प्रद्युम्नोमिति विक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धेकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेव प्रद्युम्नोमिति विक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च
जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धेकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेव प्रद्युम्नोमिति विक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धेकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेव प्रद्युम्नोमिति विक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धेकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेव प्रद्युम्नोमिति विक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धेकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेव प्रद्युम्नोमिति विक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः
सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपती कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः श्रीधरः पुंडरीकाक्षः सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धेकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानंत गोविंदो विष्णुर्वेंकटनायकः सर्वदेवैक शरणं सर्वदेवैक देवतं समस्तदेव कवचं सर्वदेव शिखामणिः वेंकटेशो वासुदेव प्रद्युम्नोमिति विक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेंकटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपती कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः श्रीधरः पुंडरीकाक्षः सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धेकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानंत गोविंदो विष्णुर्वेंकटनायकः सर्वदेवैक शरणं सर्वदेवैक देवतं समस्तदेव कवचं सर्वदेव शिखामणिः वेंकटेशो वासुदेव प्रद्युम्नोमिति विक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेंकटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपती कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः श्रीधरः पुंडरीकाक्षः सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धेकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानंत गोविंदो विष्णुर्वेंकटनायकः सर्वदेवैक शरणं सर्वदेवैक देवतं समस्तदेव कवचं सर्वदेव शिखामणिः वेंकटेशो वासुदेव प्रद्युम्नोमिति विक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेंकटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपती कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः श्रीधरः पुंडरीकाक्षः सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धेकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानंत गोविंदो विष्णुर्वेंकटनायकः सर्वदेवैक शरणं सर्वदेवैक देवतं समस्तदेव कवचं सर्वदेव शिखामणिः वेंकटेशो वासुदेव प्रद्युम्नोमिति विक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेंकटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः
गोविंदो गोपती कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः। श्रीधरः पुंडरीकाक्षः सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेव प्रद्युम्नोमिति विक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपती कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः। श्रीधरः पुंडरीकाक्षः सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेव प्रद्युम्नोमिति विक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपती कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः। श्रीधरः पुंडरीकाक्षः सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेव प्रद्युम्नोमिति विक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपती कृष्णः केशवो गरुडध्वजः वराहो वामनेशेव नारायण अधोषजः। श्रीधरः पुंडरीकाक्षः सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेव प्रद्युम्नोमिति विक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपती कृष्णः केशवो गरुडध्वजः
वराहो वामनेशेव नारायण अधोषजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोळपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृभयनाशनः श्रीरामो रामभद्रश्च भवबन्धेकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः फलश्रुति इतीदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तोमुच्यते रोगात् बद्धो मुच्येत बन्धनात् यदधिष्ठतमं लोके तत तत प्राप्नोत्य संशयः ऐश्वर्यं राजसम्मानं भक्तिमुक्तिफलप्रदम् विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकम् मायावी परमानन्दं त्वक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः इति ब्रह्माण्डपुराणे ब्रह्मानारदसंवादे श्रीवेङ्कटेशस्तोत्रं सम्पूर्णं। श्रीकृष्णार्पणमस्तु।